जीवनविजयः। आत्मविश्वासः, कर्मकुशलता, दृढनिश्चयः, स्थिरोत्साहः, कठिनप्रयत्नादयः गुणाः जीवनविजयमाप्तुम् अस्माकं साहाय्यं कुर्वन्ति। एवं महात्मनां जीवितपथां स्वांशीकरणेन वयं जीवनविजयं प्राप्नुमः। एककेऽस्मिन् जयसन्ततं बाबासाहेब अम्बेडकर् इति पाठद्वयं समावेशितं भवति। सप्तमः पाठः जयसन्ततम्। चित्रे किं किं दृश्यन्ते? चित्रं किं सूचयति वदतु। विश्वप्रसिद्धाः महात्मानः बह्व्यः समस्याः अतिजीव्य एव जीवनविजयं प्राप्तवन्तः। तेषां दृढनिश्चयः, प्रयत्नः, आत्मस्थैर्यं च अस्मान् सर्वदा प्रचोदयति। एकः बालः आसीत्। बाल्ये एव सः पादकन्दुकक्रीडायाम् अतीव समर्थः आसीत्। सः बालः पुरस्कारेण सम्मानितोऽभवत्। तस्य माता, पिता, मातामही च नितरां सन्तुष्टाः आसन्। किन्तु अविलम्बेनैव बालोऽयं रोगेण पीडितः। तस्य शरीरस्य वृद्धिः मन्दीभवति स्म। क्रीडितुम् अशक्तः सः अतीव दुःखितोऽभवत्। बान्धवाश्च निस्सहायाः जाताः। बालकस्य एताम् अवस्थां श्रुत्वा एकः परिशीलकः तस्मै साहाय्यम् अकरोत्। परिशीलकस्य प्रोत्साहेन समं स्वमनोबलेन सर्वान् प्रतिबन्धान् सोढ्वा एषः क्रीडायां बद्धश्रद्धः अभवत्। सः कालान्तरे वर्ल्ड कप जेता अभवत्। एष एव विश्वप्रसिद्धः पादकन्दुकक्रीडकः लयनल् मेस्सी। कठिनेन प्रयत्नेन क्लेशादीन् जयसन्ततम् आलस्यं तु सदा त्याज्यं प्रयत्नं कुरु सर्वदा।